अवशोधारम् अवदातारम् अवधातारम् अवानुचानमयं शिष्यम् अवपश्चातातम् अवपुरस्तातम् अवोत्तरातातम् अवदक्षिणातातम् अवचोधातातम् अवधरातातम् सर्वतोमा पाहि पाहि समत्तातम् त्वं वाङ्मयं त्वं चिन्मयं त्वमानन्दं त्वं ब्रह्ममयं त्वं सच्चिदानन्दासिद्धियो सर्वं जगदिदं त्वयि प्रकृतेति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु ब्रह्मभुवाय स्वरं अनादि पूर्वमुच्चार्य वर्णादि तदनन्तरं कारेण रुद्धं एतत् मनुस्वरूपं ककार पूर्वरूपं अकारो मध्यमरूपं अनुस्वार शान्तरूपं बिन्दुरुतः ओम गणपते नमः एकदन्ताय पाशमं कुशधारणं रुदं च वर्धे हस्ते बिभ्राणं वृषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं ध्यायन्ति यो निधि नित्यं स योगी योगिनां वरं नमो वातपते श्री वरदमूर्ते नमो नमः। आता हे त्वं गुणत्रय नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवं शिष्यम् अवपश्चातातम् अवपुरस्तातम् अवोत्तरातातम् अवदक्षिणातातम् अवचोर्धातातम् अवधारातातम् सर्वतोमा पाहि पाहि सचिन्मयं त्वचिन्मयं त्वमानन्दसमं त्वमानन्दमयं त्वं नन्दमयं त्वं ब्रह्ममयं त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वं